नमस्ते ललिते देवी श्रीमत्सिंहासनेश्वरी भक्तानामिष्टदे माता श्री अभिरामी नमोऽस्तु ते चन्द्रोदयं कृतवती ताडङ्गे महेश्वरी आयुर्देहि जगन्माता श्री अभिरामी नमोऽस्तु दे शरणागतवल्सले आरोग्यं देहि मे नित्यं श्री अभिरामी नमोऽस्तु दे कल्याणी मङ्गलं देहि जगत्मङ्गलकारिणी ऐश्वर्यं देहि मे नित्यं श्री अभिरामी नमोऽस्तु ते चन्द्रमण्डलमध्यस्थे महात्रिपुरसुन्दरी श्रीचक्रराजनिलये श्री अभिरामी नमोऽस्तु राजीवलोचने पूर्णचन्द्रविदायिनी सौभाग्यं देहि मे नित्यं श्री अभिरामी नमोऽस्तु ते गणेशस्कन्दजननी वेदरूपे धनेश्वरी विद्यां च देहि मे कीर्तिं श्री अभिरामी नमोऽस्तु दे सुवासिनी प्रिये माता सौमङ्गल्यविवर्तिनी मङ्गल्यं देहि मे नित्यं श्री अभिरामी नमोऽस्तु दे मार्कण्डेयमहाभक्त सुब्रह्मण्यसुपूजिते दे। श्रीराजराजेश्वरी देवी श्री अभिरामी नमोऽस्तु ते सान्निध्यं कुरु कल्याणी मम पूजागृहे शुभे बिम्बे दीपे तदा पुष्पे हरिद्राकुङ्कुमे मम श्री अभिरामी इदं स्तोत्रं यप्पडेत् शक्तिसन्निधौ आयुर्बलं यशोवर्चो मङ्गलं च सुख।